श्रीगुरुभ्यो नमः। हरिः ॐ। आदित्येभ्यो भुवद्वद्भ्यः भुवद्वद्भ्यश्चरुम् भुवद्वद्भ्य इति भुवद्वद्भ्यः चरुण्णिः निर्वपेत् वपेद्भूतिकामः भूतिकाम आदित्याः भूतिकाम इति भूतिकामः आदित्या वै वा एतम् भूत्यै प्रतिनुदन्ते नुदन्ते यः योऽलम् अलम् भूत्यै सन्भूतिम् भूतिर्न प्राप्नोति प्राप्नोत्यादित्यान् प्राप्नोतीति प्राप्नोति आदित्यानेव एव भुवद्वतः भुवद्वतः स्वेन भुवद्वत इति भुवद्वतः स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति ते तनेव एनम् भूतिम् गमयन्ति भवत्येव आदित्येभ्यो धारयद्वद्भ्यश्चरुम् धारयद्वद्भ्य इति धारयद्वद्भ्यः चरुण्णिः निर्वपेत् वपेदपरुद्धः अपरुद्धो वा अपरुद्ध इत्यपरुद्धः वापरुध्यमानः अपरुध्यमानो वा अपरुध्यमान इत्यपरुध्यमानः वाद्याः आदित्या वै वा अपरोद्धारः अपरोद्धार आदित्याः अपरोद्धार इत्यपरोद्धारः आदित्या अवगमयितारः अवगमयितार आदित्यान् अवगमयितार इत्यवगमयितारः आदित्यानेव धारयद्वतः धारयद्वतः स्वेन धारयद्वत इति धारयद्वतः स्वेन भागधेयेनेति भागधेयेन उपधावति धावति ते तनेव एनम् विषिदाध्रति दाध्रत्यनपरुध्यः अनपरुध्यो भवति अनपरुध्य इत्यनपरुध्यः भवत्यदिते अदितेनो अनुमन्यस्व मन्यस्वेति इत्यपरुध्यमानः अपरुध्यमानोऽस्य अपरुध्यमान इत्यपरुध्यमानः अस्य पदमा आददीत ददीतेयम् इयम् वै वा अदितिः इयमेव अस्मै राज्यमनो अनुमन्यते सत्याशीः आशीरित्याशीः इत्याह आह सत्यामेव आशिषम् कुरुते
आशिषमित्याशिषम् कुरुत इह मनः मन इति इत्याह आह प्रजाः प्रजा एव प्रजा इति प्रजाः एवास्मै अस्मै समनसः समनसः करोति समनस इति स मनसः करोत्युप प्रेत इदमरुतः मरुतः सुदानवः सुदानवहेना सुदानव इति सुदानवः येना विश्पतिना विश्पतिनाभि अभ्यमुम् अमुगुम् राजानम् राजानमिति इत्याह आह मारुति मारुति वै विज्येष्ठः ज्येष्ठो विश्पतिः विश्पतिर्विषा विषैव एवैनम् येनकम् राष्ट्रेण राष्ट्रेण समर्थयति अर्धयति यः परस्तात् परस्तात् ग्राम्यवादी ग्राम्यवादी स्यात् ग्राम्यवादीति ग्राम्यवादी स्यात् तस्य गृहात् व्रीहीणा आहरेत् हरेत् शुक्लागश्च कृष्णागश्च चिनुयाद्ये ये शुक्लाः स्योस्ताम् तवादित्यम् आदित्यम् चरुण्निः निर्वपेत् वपेदादित्या आदित्या वै देवतया देवतया विद्विषम् विषमेव देवाव अवगच्छति गच्छत्यवगता अवगतास्य अवगतेत्यवगता अस्य विडनवगतम् अनवगतम् राष्ट्रम् अनवगतमित्यनवगतम् राष्ट्रमिति इत्याहुः आहुर्ये ये कृष्णाः स्योस्तम् तम् वारुणम् चरुण्निः निर्वपेत् वपेद्वारुणम् वै राष्ट्रमुभे इत्युभे एव विषम् च राष्ट्रम् चाव अवगच्छति गच्छति यदि नावगच्छेत् अवगच्छेदिमम् अवगच्छेदित्यवगच्छेत् अहमादित्येभ्यो भागन्निः निर्वपामि वपाम्या अमुष्यै विषोऽवगन्तोः अवगन्तोरिति अवगन्तोरित्यवगन्तोः इति निर्वपेत् वपेदादित्याः आदित्या एवैनम् भागधेयम् प्रेप्सन्तः भागधेयमिति भागधेयम्
प्रेप्सन्तो विषम् प्रेप्सन्त इति प्राप्सन्तः विषमव अवगमयन्ति गमयन्ति यदि नावगच्छेत् अवगच्छेदाश्वत्थान् अवगच्छेदित्यवगच्छेत् आश्वत्थान् मयूखान् सप्त मध्यमेषायामिति मध्यमा ईशायाम् उपहन्यादिदम् इदमहम् आदित्यान् बध्नाम्या अमुष्यै अवगन्तोरित्यवगन्तोरित्यवगन्तोः इत्यादित्याः आदित्या एवैनम् बद्धवीरा विषम् बद्धवीरा इति बद्धवीराः विषमव अवगमयन्ति यदि नावगच्छेत् अवगच्छेदेतम् अवगच्छेदित्यवगच्छेत् आदित्यम् चरुण्यः निर्भवेदिध्मेऽपि अपि मयूखान् अनपरुध्यमित्यनपरुध्यम् एवाव अवगच्छति गच्छत्याश्वत्थाः आश्वत्था भवन्ति मरुताम् वै वा एतदोजः ओजोजते यदश्वत्थः अश्वत्थ ओजसैव एव विषमव अवगच्छति सप्त भवन्ति सप्तगणा वै सप्तगणा इति सप्तगणाः वै मरुतो गणशः गणश इति गणशः एव विषमव अवगच्छति गच्छतीति गच्छति देवा वै मृत्योरभिभयोः अभिभयुस्ते ते प्रजापतिमिति प्रजापतिम् उपाधावन् अधावन्तेभ्यः तेभ्य एताम् प्राजापत्यागुम् प्राजापत्यामिति प्राजापत्याम् शतकृष्णलान्निः शतकृष्णलामिति शतकृष्णलाम् निरवपते अवपत्तया तयैव एवैषो येष्वमृतम् अमृतमदधात् अदधाद्यः यो मृत्योर्बिभीयात् तस्मा एताम् प्राजापत्यागुम् शतकृष्णलाम् प्राजापत्यामिति प्राजापत्याम् शतकृष्णलान्निः शतकृष्णलामिति शतकृष्णलाः निर्वपेत् प्रजापतिमेव
प्रजापतिमिति प्रजापतिम् एव स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति सः स अस्मिन्नायुः आयुर्दधाति सर्वमायुः आयुरेति येति शतकृष्णला भवति शतकृष्णलेति शतकृष्णला भवति शतायुः पुरुषः शतायुरिति शतायुः पुरुषः शतेन्द्रियः आयुषी शतेन्द्रिय इति शता इन्द्रियः आयुष्येव एवेन्द्रिये इन्द्रिये प्रतिष्ठति घृते भवति भवत्यायुः आयुर्वै घृतमृतम् अमृतको हिरण्यमायुः आयुश्च चैव एवास्मै अमृतम् च समीची दधाति समीची दधाति चत्वारि कृष्णलानि चत्वारीति चत्वारि कृष्णलान्यव अवद्यति यदि चतुरवत्तस्याप्त्यै चतुरवत्तस्येति चतुः अवत्तस्य आप्या एकधा ब्रह्मणे एकधेत्येकधा ब्रह्मण उपहरति हरत्येकधा एकधेत्येकधा एव यजमान आयुः दधात्यसौ असावादित्यः आदित्यो न व्यरोचत अरोचत तस्मै देवाः प्रायश्चित्तिमैच्छन् ऐच्छन् तस्मा एतगो शौर्यम् चरुण्निः निरवपन् अवपन्तेन तेनैव एवास्मिन् रुषमदधुः अदधुर्यः यो ब्रह्मवर्चसकामः ब्रह्मवर्चसकामयति ब्रह्मवर्चसकामः स्यात् तस्मा एतगुं शौर्यम् चरुण्निः निर्वपेद अमुमेव एवादित्यम् आदित्यग्स्वेन भागधेयेनेति भागधेयेन उपधावति धावति सः स अस्मिन् ब्रह्मवर्चसम् दधाति ब्रह्मवर्चसमिति ब्रह्मवर्चसम् दधाति ब्रह्मवर्चस्येव ब्रह्मवर्चसेति ब्रह्मवर्चसी एव भवत्युभयतः उभयतो रुक्मौ भवतः उभयत एवास्मिन् रुचम् दधाति प्रयाजे
प्रयाजे प्रयाजे कृष्णलम् प्रयाजे प्रयाजगिति प्रयाजे प्रयाजे कृष्णलम् जुहोति जुहोति दिग्भ्यः दिग्भ्य एव दिग्भ्यगिति दिग्भ्यः एवास्मै अस्मै ब्रह्मवर्चसम् ब्रह्मवर्चसमव ब्रह्मवर्चसमिति ब्रह्म वर्चसम् अवरुन्धे रुन्ध आग्नेयम् आग्नेयमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत् वपेत् सावित्रम् सावित्रम् द्वादशकपालम् द्वादशकपालम् भूम्यै द्वादशकपालमिति द्वादशकपालम् भूम्यै चरम् चरो यः कामयेत कामयेत हिरण्यम् हिरण्यम् विन्देय विन्देय हिरण्यम् हिरण्यम् मोप उपनमेत् नमेदिति इति यत् यदाग्नेयः आग्नेयो भवति भवत्याग्नेयम् आग्नेयम् वै हिरण्यम् हिरण्यम् यस्यैव एव हिरण्यम् हिरण्यम् तेनैव एवैनत् एनद्विन्दते विन्दते सावित्रः सावित्रो भवति भवति सवितृप्रसूतः सवितृप्रसूत एव सवितृप्रसूत इति सवितृप्रसूतः एवैनत् एनद्विन्दते विन्दते भूम्यै भूम्यै चरुः चरुर्भवति भवत्यस्याम् अस्यामेव एवैनत् एनद्विन्दते विन्दत उपैनम् एनगुम् हिरण्यम् हिरण्यम् नमति नमति वै वा एषः एष इन्द्रियेण इन्द्रियेण वीर्येण वीर्येणर्ध्यते रध्यते यः यो हिरण्यम् हिरण्यम् विन्दते विन्दत एतामेव एव निर्वपेत् वपेद्धिरण्यम् हिरण्यम् विद्वा नेन्द्रियेण इन्द्रियेण वीर्येण वीर्येण व्यर्ध्यते रध्यत एतामेव एव निर्वपेत् वपेद्यस्य हिरण्यम् हिरण्यम् नश्येत् नश्येद्यत् यदाग्नेयः आग्नेयो भवति भवत्याग्नेयम् आग्नेयम् वै हिरण्यम् हिरण्यम् यस्यैव एव हिरण्यम् हिरण्यम् तेनैव एवैनत् एनद्विन्दति विन्दति सावित्रः सावित्रो भवति भवति सवितृप्रसूतः सवितृप्रसूत एव सवितृप्रसूत इति सवितृप्रसूतः एवैनत् एनद्विन्दति विन्दति भूम्यै भूम्यै चरुः चरुर्भवति भवत्यस्याम् अस्याम् वा एतत् एतन्नश्यति नश्यति यन्नश्यति नश्यत्यस्याम् अस्यामेव एवैनत् एनद्विन्दति विन्दतीन्द्रः इन्द्रस्त्वष्टुः त्वष्टुः सोममभीषः
अभीषः विपत् अभीषहेत्यभिसः अभिवत्सः स विश्वङ् विश्वङ्वि व्यार्च्छत् आर्च्छत्सः स इन्द्रियेण इन्द्रियेण सोमपीठेन सोमपीठेन वि सोमपीठेनेति सोमपीठेन व्याध्यत आध्यतसः स यद् यदूर्ध्वम् ऊर्ध्वमुदवमीत् उदवमीत्रे उदवमीदित्युत् अवमीत् ते श्यामाकाः श्यामाका अभवन् अभवन् सः स प्रजापतिम् प्रजापतिमुपा प्रजापतिमिति प्रजापतिम् उपाधावत् अधावत्तस्मै तस्मा एतगुं सोमेन्द्रम् सोमेन्द्रग्श्यामाकम् श्यामाकम् चरुम् चरुण्यः निरवपत् अवपत्तेन तेनैव एवास्मिन् अस्मिन्निन्द्रियम् इन्द्रियकुम् सोमपीठम् सोमपीठमदधात् सोमपीठमिति सोमपीठम् अदधाद्वै वा एषः एष इन्द्रियेण इन्द्रियेण सोमपीठेन सोमपीठेनर्ध्यते सोमपीठेनेति सोमपीठेन ऋध्यते यः यः सोमम् सोमम् वमिति वमिति यः यः सोमभामी सोमभामी स्यात् सोमभामीति सोमभामी स्यात् तस्मै तस्मा एतगुं सोमेन्द्रम् सोमेन्द्रग्श्यामाकम् श्यामाकम् चरुम् चरुण्यः निर्वपेत् वपेत् सोमम् सोमम् चैव एवेन्द्रम् इन्द्रम् च स्वेन स्वेन भागधेयेन भागधेयेनोपा भागधेयेनेति भागधेयेन उपधावति धावति तौ तावेव एवास्मिन् अस्मिन्निन्द्रियम् इन्द्रियगुं सोमपीठम् सोमपीठम् धत्तः सोमपीठमिति सोमपीठम् धत्तो नेन्द्रियेण इन्द्रियेण सोमपीठेन सोमपीठेन वि सोमपीठेनेति सोमपीठेन व्यर्थ्यते रध्यते यत् सौम्यः सौम्यो भवति भवति सोमपीठम् सोमपीठमेव सोमपीठमिति सोमपीठम् एवाव अवरुन्धे रुन्धे यत् यदैन्द्रः ऐन्द्रो भवति भवतीन्द्रियम् इन्द्रियम् वै सोमपीठः सोमपीठ इन्द्रियम् सोमपीठ इति सोमपीठः इन्द्रियमेव एव सोमपीठम् सोमपीठमव सोमपीठमिति सोमपीठम् अवरुन्धे रुन्धे श्यामाकः श्यामाको भवति भवत्येषः एष वावसः स सोमः सोमः साक्षात् साक्षादेव साक्षादिति सा अक्षात् एव सोमपीठम् सोमपीठमव सोमपीठमिति सोमपीठम् अवरुन्धे रुन्धे अग्नये धात्रे धात्रे पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम्
निर्वपेत् वपेदिन्द्राय इन्द्राय प्रदात्रे प्रदात्रे पुरोडाशम् प्रदात्र इति प्रदात्रे पुरोडाशमेकादशकपालम् एकादशकपालम् पशुकामः एकादशकपालमित्येकादशकपालम् पशुकामोऽग्निः पशुकामगिति पशुकामः अग्निरेव एवास्मै अस्मै पशून् प्रजनयति प्रजनयति वृद्धान् प्रजनयतीति प्रजनयति वृद्धानिन्द्रः इन्द्रः प्रयच्छति यच्छति दधि मधुघृतम् घृतमापः आपो धानाः धाना भवन्त्येतद्वै पशूनागो रूपेणैव एव पशूनव रुन्धे पञ्चगृहीतम् भवति पञ्चगृहीतमिति पञ्चगृहीतम् भवति पाङ्गा हि पशवो बहुरूपम् भवति बहुरूपमिति बहुरूपम् भवति बहुरूपा हि बहुरूपा इति बहुरूपाः हि पशवः समृद्ध्यै प्राजापत्यम् समृद्ध्या इति समृद्ध्यै प्राजापत्यम् भवति प्राजापत्यमिति प्राजापत्यम् भवति प्राजापत्या वै प्राजापत्या इति प्राजापत्याः वै पशवः प्रजापतिरेव प्रजापतिरिति प्रजापतिः एवास्मै पशून् प्रजनयति जनयत्यात्मा वै पुरुषस्य मधु यन्मधु मध्वग्नौ जुहोत्यात्मानमेव तद्यजमानः यजमानोऽग्नौ दधाति पङ्क्त्यौ याज्यानुवाक्ये भवतः याज्यानुवाक्ये अनुवाक्ये भवतः पाण्डः पुरुषः पान्ताः पशव आत्मानमेव निष्क्रिय पशून् निष्क्रियेति निष्क्रिया पशूनव अवरुन्धे रुन्ध इति रुन्धे पुनर्मामयेत्वेन्द्रियम् पुनरायो पुनर्भगः पुनर्ब्राह्मणमयितुमा पुनर्द्रविणमयितुमा
यन्मेद्यरेतः पृथिवीमस्कारे यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे दीर्घायुत्वाय वर्चसे यन्मे रेतः प्रसिच्यते यन्म आजायते पुनः तेन मामृतं कुरु तेन सुप्रजसं कुरु कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय